श्रीदुर्गासप्तशती स्तोत्रम्। लक्ष्मी से योगनिद्रां प्रभजति भुजगाधिशतल्पे सदर्पौ उत्पन्नौ दानवौ तच्छ्रवणमलमयाङ्गौ मधुकैटभञ्च दृष्ट्वा भीतस्य धातुः स्तुतभिरभिनुताम् आसुतौ नाशयन्तीम्। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। युद्धे निर्जित्य दैत्यस्त्रिभुवनमखिलं यस्तदीये सुधिष्णे स्वास्थाय स्वान् विधेयान् स्वयगमदसौ सक्रतां विक्रमेण। तं सामात्याप्तमित्रं महिषमपि निहत्यास्य मूर्धाधिरूढां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। विश्वोत्पत्तिप्रणाशस्थितिविहृति परे देवि घोरामरारी त्रासात्रातं कुलं नः पुनरपि च महासङ्कटेष्वीदृशेषु आविर्भूर्याः पुरस्तादिति चरणनमत्सर्वगीर्वाणवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। हन्तुं शुम्भं निशुम्भं त्रिदशगणनुतां हेमडोलां हिमाद्रौ आरूढां व्यूढदर्पान् युधि निहतवतीं धूम्रदृक्चण्डमुण्डान् चामुण्डाख्यां दधानाम् उपशमितमहारक्तबीजोपसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। ब्रह्मेशस्कन्दनारायणकिटिनरसिंहेन्द्रशक्तिः स्वभृत्याः कृत्वा हत्वा निशुम्भं जितविबुधगणं त्रासिताशेषलोकम् एकीभूयाथ शुम्भं रणशिरसि निहत्यास्थिताम् आत्तखड्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। उत्पन्नानन्दजेति स्वयमवनितले शुम्भमन्यं निशुम्भं भ्रामर्याख्यारुणाख्यं पुनरपि जननी दुर्गमाख्यं निहन्तुं भीमाशाकम्भरीति त्रुटितरिपुभटां रक्तदन्तेति जातां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रैगुण्यानां गुणानाम् अनुसरणकला केलिनानावतारैः त्रैलोक्यत्राणशीलां धनुजकुलवनी वह्निलीलां सलीलां देवीं सचिन्मयीं तां वितरितविनमत्सत्रिवर्गापवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। सिंहारूढां त्रिनेत्रां करतलविलसच्छङ्खचक्रासिरम्यां भक्ताभीष्टप्रदात्रीं रिपुमथनकरीं सर्वलोकैकवन्द्यां सर्वालङ्कारयुक्तां शशियुतमुकुटां श्यामलाङ्गीं कृशाङ्गीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रायस्व स्वामिनीति त्रिभुवनजननि प्रार्थना त्वय्यपार्था पाल्यन्तेऽभ्यर्थनायां भगवति शिशवः किं तव नन्या जनन्याः तत्तुभ्यं स्यान्नमस्येत्यवनत विबुधाह्लादिवीक्षा विसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। एतं सन्तः पठन्तु स्तवमखिलविपुज्जालतूलानलाभम् हृन्मोहध्वान्तभानुप्रथितमखिलसङ्कल्पकल्पद्रुकल्पम् दौर्गं दौर्गत्य घोरातपतु हिनकरप्रख्यमंहो गजेन्द्र श्रेणीपञ्चास्य देश्यं विपुलभयद कालाहितार्क्ष्यप्रभावम् दुर्गां देवीं शरणमहं प्रपद्ये। लक्ष्मी से योगनिद्रां प्रभजति भुजगाधिशतल्पे सदर्पौ। उत्पन्नौ दानवौ तच्छ्रवणमलमयाङ्गौ मधुकैटभञ्च दृष्ट्वा भीतस्य धातुः स्तुतभिरभिनुताम् आसुतौ नाशयन्तीम्। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। युद्धे निर्जित्य दैत्यस्त्रिभुवनमखिलं यस्तदीये सुधिष्णे स्वास्थाय स्वान् विधेयान् स्वयगमदसौ सक्रतां विक्रमेण। तं सामात्याप्तमित्रं महिषमपि निहत्यास्य मूर्धाधिरूढां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। विश्वोत्पत्तिप्रणाशस्थितिविहृति परे देवि घोरामरारी त्रासात्रातं कुलं नः पुनरपि च महासङ्कटेष्वीदृशेषु आविर्भूर्याः पुरस्तादिति चरणनमत्सर्वगीर्वाणवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। हन्तुं शुम्भं निशुम्भं त्रिदशगणनुतां हेमडोलां हिमाद्रौ आरूढां व्यूढदर्पान् युधि निहतवतीं धूम्रदृक्चण्डमुण्डान् चामुण्डाख्यां दधानाम् उपशमितमहारक्तबीजोपसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। ब्रह्मेशस्कन्दनारायणकिटिनरसिंहेन्द्रशक्तिः स्वभृत्याः कृत्वा हत्वा निशुम्भं जितविबुधगणं त्रासिताशेषलोकम् एकीभूयाथ शुम्भं रणशिरसि निहत्यास्थिताम् आत्तखड्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। उत्पन्नानन्दजेति स्वयमवनितले शुम्भमन्यं निशुम्भं भ्रामर्याख्यारुणाख्यं पुनरपि जननी दुर्गमाख्यं निहन्तुं भीमाशाकम्भरीति त्रुटितरिपुभटां रक्तदन्तेति जातां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रैगुण्यानां गुणानाम् अनुसरणकला केलिनानावतारैः त्रैलोक्यत्राणशीलां धनुजकुलवनी वह्निलीलां सलीलां देवीं सचिन्मयीं तां वितरितविनमत्सत्रिवर्गापवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। सिंहारूढां त्रिनेत्रां करतलविलसच्छङ्खचक्रासिरम्यां भक्ताभीष्टप्रदात्रीं रिपुमथनकरीं सर्वलोकैकवन्द्यां सर्वालङ्कारयुक्तां शशियुतमुकुटां श्यामलाङ्गीं कृशाङ्गीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रायस्व स्वामिनीति त्रिभुवनजननि प्रार्थना त्वय्यपार्था पाल्यन्तेऽभ्यर्थनायां भगवति शिशवः किं तव नन्या जनन्याः तत्तुभ्यं स्यान्नमस्येत्यवनत विबुधाह्लादिवीक्षा विसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। एतं सन्तः पठन्तु स्तवमखिलविपुज्जालतूलानलाभम् हृन्मोहध्वान्तभानुप्रथितमखिलसङ्कल्पकल्पद्रुकल्पम् दौर्गं दौर्गत्यघोरातपतु हिनकरप्रख्यमंहो गजेन्द्र श्रेणीपञ्चास्य देश्यं विपुलभयद कालाहितार्क्ष्यप्रभावम् दुर्गां देवीं शरणमहं प्रपद्ये। लक्ष्मीसे योगनिद्रां प्रभजति भुजगाधीशतल्पे सदर्पौ उत्पन्नौ दानवौ तच्छ्रवणमलमयाङ्गौ मधुकैटभञ्च दृष्ट्वा भीतस्य धातुः स्तुतभिरभिनुताम् आसुतौ नाशयन्तीम्। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। युद्धे निर्जित्य दैत्यस्त्रिभुवनमखिलं यस्तदीये सुधिष्णे। स्वास्थाय स्वान् विधेयान् स्वयगमदसौ सक्रतां विक्रमेण। तं सामात्याप्तमित्रं महिषमपि निहत्यास्य मूर्धाधिरूढां। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। विश्वोत्पत्तिप्रणाशस्थितिविहृति परे देवि घोरामरारी। त्रासात्रातं कुलं नः पुनरपि च महासङ्कटेष्वीदृशेषु। आविर्भूर्याः पुरस्तादिति चरणनमत्सर्वगीर्वाणवर्गां। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। हन्तुं शुम्भं निशुम्भं त्रिदशगणनुतां हेमडोलां हिमाद्रौ। आरूढां व्यूढदर्पान् युधि निहतवतीं धूम्रदृक्चण्डमुण्डान्। चामुण्डाख्यां दधानाम् उपशमितमहारक्तबीजोपसर्गां। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। ब्रह्मेशस्कन्द नारायणकिटिनरसिंहेन्द्रशक्तिः स्वभृत्याः। कृत्वा हत्वा निशुम्भं जितविबुधगणं त्रासिताशेषलोकम्। एकीभूयाथ शुम्भं रणशिरसि निहत्यास्थिताम् आत्तखड्गां। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। उत्पन्नानन्दजेति स्वयमवनितले शुम्भमन्यं निशुम्भं। भ्रामर्याख्यारुणाख्यं पुनरपि जननी दुर्गमाख्यं निहन्तुं। भीमाशाकम्भरीति त्रुटितरिपुभटां रक्तदन्तेति जातां। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रैगुण्यानां गुणानाम् अनुसरणकला केलिनानावतारैः। त्रैलोक्यत्राणशीलां दनुजकुलवनी वह्निलीलां सलीलां। देवीं सचिन्मयीं तां वितरितविनमत्सत्रिवर्गापवर्गां। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। सिंहारूढां त्रिनेत्रां करतलविलसच्छङ्खचक्रासिरम्यां। भक्ताभीष्टप्रदात्रीं रिपुमथनकरीं सर्वलोकैकवन्द्यां। सर्वालङ्कारयुक्तां शशियुतमुकुटां श्यामलाङ्गीं कृशाङ्गीं। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रायस्व स्वामिनीति त्रिभुवनजननि प्रार्थना त्वय्यपार्था। पाल्यन्तेऽभ्यर्थनायां भगवति शिशवः किं तव नन्या जनन्याः। तत्तुभ्यं स्यान्नमस्येत्यवनत विबुधाह्लादिवीक्षा विसर्गां। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। एतं सन्तः पठन्तु स्तवमखिलविपुज्जालतूलानलाभम्। हृन्मोहध्वान्तभानुप्रथितमखिलसङ्कल्पकल्पद्रुकल्पं। दौर्गं दौर्गत्यघोरातपतु हिनकरप्रख्यमंहो गजेन्द्र। श्रेणीपञ्चास्य देश्यं विपुलभयद कालाहितार्क्ष्यप्रभावम्। दुर्गां देवीं शरणमहं प्रपद्ये। लक्ष्मी से योगनिद्रां प्रभजति भुजगाधीशतल्पे सदर्पौ। उत्पन्नौ दानवौ तच्छ्रवणमलमयाङ्गौ मधुकैटभञ्च। दृष्ट्वा भीतस्य धातुः स्तुतभिरभिनुताम् आसुतौ नाशयन्तीम्। दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। युद्धे निर्जित्य दैत्यस्त्रिभुवनमखिलं यस्तदीये सुधिष्णे। स्वास्थाय स्वान् विधेयान् स्वयगमदसौ सक्रतां विक्रमेण। तं सामात्याप्तमित्रं महिषमपि निहत्यास्य मूर्धाधिरूढां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। विश्वोत्पत्तिप्रणाशस्थितिविहृति परे देवि घोरामरारी त्रासात्रातं कुलं नः पुनरपि च महासङ्कटेष्वीदृशेषु आविर्भूर्याः पुरस्तादिति चरणनमत्सर्वगीर्वाणवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। हन्तुं शुम्भं निशुम्भं त्रिदशगणनुतां हेमडोलां हिमाद्रौ आरूढां व्यूढदर्पान् युधि निहतवतीं धूम्रदृक्चण्डमुण्डान् चामुण्डाख्यां दधानाम् उपशमितमहारक्तबीजोपसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। ब्रह्मेशस्कन्द नारायणकिटिनरसिंहेन्द्रशक्तिः स्वभृत्याः कृत्वा हत्वा निशुम्भं जितविबुधगणं त्रासिताशेषलोकम् एकीभूयाथ शुम्भं रणशिरसि निहत्यास्थिताम् आत्तखड्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। उत्पन्नानन्दजेति स्वयमवनितले शुम्भमन्यं निशुम्भं भ्रामर्याख्यारुणाख्यं पुनरपि जननी दुर्गमाख्यं निहन्तुं भीमाशाकम्भरीति त्रुटितरिपुभटां रक्तदन्तेति जातां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रैगुण्यानां गुणानाम् अनुसरणकला केलिनानावतारैः त्रैलोक्यत्राणशीलां दनुजकुलवनी वह्निलीलां सलीलां देवीं सचिन्मयीं तां वितरितविनमत्सत्रिवर्गापवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। सिंहारूढां त्रिनेत्रां करतलविलसच्छङ्खचक्रासिरम्यां भक्ताभीष्टप्रदात्रीं रिपुमथनकरीं सर्वलोकैकवन्द्यां सर्वालङ्कारयुक्तां शशियुतमुकुटां श्यामलाङ्गीं कृशाङ्गीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रायस्व स्वामिनीति त्रिभुवनजननि प्रार्थना त्वय्यपार्था पाल्यन्तेऽभ्यर्थनायां भगवति शिशवः किं तव नन्या जनन्याः तत्तुभ्यं स्यान्नमस्येत्यवनत विबुधाह्लादिवीक्षा विसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। एतं सन्तः पठन्तु स्तवमखिलविपुज्जालतूलानलाभम् हृन्मोहध्वान्तभानुप्रथितमखिलसङ्कल्पकल्पद्रुकल्पं दौर्गं दौर्गत्यघोरातपतु हिनकरप्रख्यमंहो गजेन्द्र श्रेणीपञ्चास्य देश्यं विपुलभयद कालाहितार्क्ष्यप्रभावम् दुर्गां देवीं शरणमहं प्रपद्ये। लक्ष्मी से योगनिद्रां प्रभजति भुजगाधीशतल्पे सदर्पौ उत्पन्नौ दानवौ तच्छ्रवणमलमयाङ्गौ मधुकैटभञ्च दृष्ट्वा भीतस्य धातुः स्तुतभिरभिनुताम् आसुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। युद्धे निर्जित्य दैत्यस्त्रिभुवनमखिलं यस्तदीये सुधिष्णे स्वास्थाय स्वान् विधेयान् स्वयगमदसौ सक्रतां विक्रमेण। तं सामात्याप्तमित्रं महिषमपि निहत्यास्य मूर्धाधिरूढां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। विश्वोत्पत्तिप्रणाशस्थितिविहृतिपरे देवि घोरामरारी त्रासात्रातं कुलं नः पुनरपि च महासङ्कटेष्वीदृशेषु। आविर्भूर्याः पुरस्तादिति चरणनमत्सर्वगीर्वाणवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। हन्तुं शुम्भं निशुम्भं त्रिदशगणनुतां हेमडोलां हिमाद्रौ आरूढां व्यूढदर्पान् युधि निहतवतीं धूम्रदृक्चण्डमुण्डान् चामुण्डाख्यां दधानाम् उपशमितमहारक्तबीजोपसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। ब्रह्मेशस्कन्द नारायणकिटिनरसिंहेन्द्रशक्तिः स्वभृत्याः कृत्वा हत्वा निशुम्भं जितविबुधगणं त्रासिताशेषलोकम्। एकीभूयाथ शुम्भं रणशिरसि निहत्यास्थिताम् आत्तखड्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। उत्पन्नानन्दजेति स्वयमवनितले शुम्भमन्यं निशुम्भं भ्रामर्याख्यारुणाख्यं पुनरपि जननी दुर्गमाख्यं निहन्तुं भीमाशाकम्भरीति त्रुटितरिपुभटां रक्तदन्तेति जातां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रैगुण्यानां गुणानाम् अनुसरणकला केलिनानावतारैः त्रैलोक्यत्राणशीलां धनुजकुलवनी वह्निलीलां सलीलां देवीं सचिन्मयीं तां वितरितविनमत्सत्रिवर्गापवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। सिंहारूढां त्रिनेत्रां करतलविलसच्छङ्खचक्रासिरम्यां भक्ताभीष्टप्रदात्रीं रिपुमथनकरीं सर्वलोकैकवन्द्यां सर्वालङ्कारयुक्तां शशियुतमुकुटां श्यामलाङ्गीं कृशाङ्गीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रायस्व स्वामिनीति त्रिभुवनजननि प्रार्थना त्वय्यपार्था पाल्यन्तेऽभ्यर्थनायां भगवति शिशवः किं तव नन्या जनन्याः तत्तुभ्यं स्यान्नमस्येत्यवनत विबुधाह्लादिवीक्षा विसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। एतं सन्तः पठन्तु स्तवमखिलविपुज्जालतूलानलाभम् हृन्मोहध्वान्तभानुप्रथितमखिलसङ्कल्पकल्पद्रुकल्पं दौर्गं दौर्गत्यघोरातपतु हिनकरप्रख्यमंहो गजेन्द्र श्रेणीपञ्चास्य देश्यं विपुलभयद कालाहितार्क्ष्यप्रभावम् दुर्गां देवीं शरणमहं प्रपद्ये। श्री दुर्गा सप्तशती स्तोत्रम संपूर्णम। प्रिय दर्शकों, नवरात्रि के इन दिनों में आप इस दुर्गा सप्तशती के स्तोत्र से संपूर्ण दुर्गा सप्तशती पाठ का फल प्राप्त करें। आप पाठ अवश्य श्रवण करें और चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ दुर्गे।